इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्य वार्ताः। गुजरात विधानसभा निर्वाचनस्य द्वितीय चरणाय नामांकन पत्र प्रपूरणस्य अद्य अन्तिम दिनांकः अस्ति। काशी तमिल संगमम् अद्य वाराणसी नगरे समारब्धम्। तमिलनाडुतः प्रतिनिधीनां प्रथमं दलं श्वः रात्रौ वाराणसीं प्राप्स्यति। प्रवर्तन निदेशालयः कथिता वैधोत्खनन प्रकरणे धनशोधनान्वीक्षणं निध्याय झारखण्डस्य मुख्यमन्त्रिणा हेमन्त सोरेन इत्यनेन समं परिपृच्छाम् अकरोत्। राजनीतिक बलाभावेन कोविड सूच्यौषधाय कोवैक्सीन इत्यस्मै स्वीकृतिः प्रदत्ता इति संचारवाहिनीनां समाचाराणि प्रशासनेन खण्डितानि। श्वः नवदिल्ल्यां नो मनी फॉर टेरर सम्मेलनम् आयोजयिष्यते। सम्मेलनस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी करिष्यति। अपि च ऋतुविज्ञान विभागेन उत्तर भारतस्य केषुचित् भागेषु आगामिषु दिनेषु शीतस्थितेः सम्भावना प्रकटिता अस्ति। गुजरात विधानसभा निर्वाचनस्य द्वितीय चरणाय नामांकन पत्र प्रपूरणस्य अद्य अन्तिम दिनांकः अस्ति। एतस्मिन् चरणे साम्प्रतं यावत् 19,700 प्रत्याशिनः नामांकनाय आवेदनं कृतवन्तः। पत्राणाम् अन्वीक्षणं श्वः भविष्यति। तत्रैव राज्ये विधानसभा निर्वाचनस्य प्रथम चरणात्मक निर्वाचनाय नाम प्रत्यावर्तनस्य अद्य अवसानतिथिः अस्ति। अत्रांतरे निर्वाचनायोगः मतदातृषु मतदानं प्रति जागरूकता वर्धनाय सर्वसम्भवं प्रयासं समाचरति। केन्द्रीय मन्त्री मनसुख मंडाविया, मुख्यमंत्री भूपेन्द्र पटेलः अथ भाजपादलस्य वरिष्ठाः नेतारः नामांकन पत्र प्रपूरणम् उद्दिश्य दलस्य प्रत्याशिभिः सह सन्ति। कांग्रेस पक्षतः राज्यसभा सांसदः अमीबेन याज्ञनिकः, राज्यस्य वरिष्ठा नेता शैलेश परमारः अद्य निज नामांकन पत्रं प्रपूरितवन्तः। काशी तमिल संगमम् अद्य वाराणसी नगरे समारब्धम्। तमिलनाडुतः प्रतिनिधीनां प्रथमं दलं श्वः रात्रौ वाराणसीं प्राप्स्यति। एतत् संगमम् आयोजनं केन्द्र प्रशासनस्य आजादी का अमृत महोत्सव इत्येतस्य अथ एक भारत श्रेष्ठ भारत इत्येतस्य भावनायाः प्रतिष्ठापनाय विधीयमानम् अस्ति। शिक्षा मन्त्रालये भारतीय भाषाणां संवर्धनाय प्रतिष्ठापितायाः उच्च अधिकार प्राप्त समितेः अध्यक्षः प्रथितः शिक्षाविच्च प्रोफेसर चमुकृष्ण शास्त्री आकाशवाणीं सूचितवान् यत् काशी तमिल संगमं भाषास्तरानुगुणं पृथक् क्षेत्रद्वयं संयोजयिष्यति। सः सूचितवान् यत् तमिलनाडोः प्रतिनिधिमण्डलं काशी विश्वनाथ मन्दिरम्, अयोध्या मन्दिरम् अथ प्रयागराजं गमिष्यति अथ वाराणस्यां प्रसिद्धे गंगा आरती कार्यक्रमे सम्मिलितं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी एतस्य कार्यक्रमस्य शनिवासरे औपचारिकम् उद्घाटनं करिष्यति। काशी तमिल संगमम् इति आयोजनस्य उद्देश्यं देशस्य महत्वपूर्णयोः तमिलनाडु काशीति शिक्षणपीठद्वययोः मध्ये शताब्दी पुरातनानां सम्पर्काणां नूतनरीत्या पुनः प्रतिष्ठापनम् अस्ति। आकाशवाण्या समं संवाद प्रसंगे काशीं समागता एका तमिल वास्तव्या अर्चना रामचन्द्रन वाराणस्याः विकासाय प्रधानमन्त्रिणे धन्यवादं प्रदत्तवती। उक्तवती यत् काशी तमिल संगमं संस्कृतिद्वयं परस्परं संयोजयिष्यति। प्रवर्तन निदेशालयः कथिता वैधोत्खनन प्रकरणेन सम्बद्धस्य 1,000 कोटितः अपि अधिकराशेः धनाशोधनान्वीक्षणं निध्याय झारखण्डस्य मुख्यमन्त्रिणा हेमन्त सोरेन इत्यनेन समं परिपृच्छाम् अकरोत्। मुख्यमंत्री हेमन्त सोरेनः अथ तदीयः भ्राता बसन्त सोरेनः रांचीस्थितं कार्यालयं उपस्थितौ आस्ताम्। मुख्यमंत्री हेमन्त सोरेनः प्रवर्तन निदेशालयं गमनात् प्राक् निजावासे पत्रकारैः समं संवादं कृतवान्। एकं पत्रं च प्रकाशितवान्। तस्मिन् पत्रे राज्ये अवैधोत्खननस्य विवरणम् उल्लिखितम् आसीत्। तेन सह समेपि मन्त्रिमण्डलीयाः मन्त्रिणः अपि उपस्थिताः अभवन्। प्रशासनेन संचारवाहिनीनां तानि समाचाराणि
ताः समाचाराः खण्डिताः यत्र लिखितम् आसीत् यत् राजनीतिक बलाभावेन कोविड सूच्यौषधाय कोवैक्सीन इत्यस्मै स्वीकृतिः प्रदत्ता। स्वास्थ्य मन्त्रालयः उक्तवान् यत् उक्ताः समाचाराः भ्रामक दुर्भावना प्रेरिताः सन्ति। राष्ट्रिय नियामक केन्द्रीय औषध मानक नियन्त्रक संघटनेन कोविड सूच्यौषधस्य आपात प्रयोगार्थं स्वीकृति प्रदानात् प्राक् वैज्ञानिक दृष्टिः आवश्यक दिशानिर्देशाः च अनुपालिताः। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जाल पटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। श्वः नवदिल्ल्यां नो मनी फॉर टेरर इति सम्मेलनम् आयोजयिष्यते। आतंकवाद विरोधी वित्त पोषण विषये आयोक्ष्यमाणस्य एतस्य तृतीय सम्मेलनस्य उद्घाटनं प्रधानमंत्री नरेन्द्र मोदी करिष्यति। द्विदिवसीये एतस्मिन् सम्मेलने आतंकवाद विरोधी वित्त पोषण विषये अन्ताराष्ट्रिय प्रशासनस्य प्रभावशीलतामवलम्ब्य विचारार्थम् अवसरः प्रदत्तः अस्ति। सम्मेलने बहुपक्षीय संघटनानां प्रमुखाः, वित्तीय कार्यवाही कार्यदलस्य प्रतिनिधिमण्डल प्रमुखाः अथ विश्वस्य 50+400 प्रतिनिधयः सहभागं कुर्वन्ति। सम्मेलनावधौ चतुर्ष् सत्रेष् विचारविमर्शाः भविष्यन्ति। अन्ताराष्ट्रियं पर्यटनं माट अद्यतः मिजोरम राज्ये समारब्धम्। पर्यटन संस्कृति पूर्वोत्तर क्षेत्र विकास मंत्री च जी किशन रेड्डी, केन्द्रीय पर्यटन राज्यमंत्री अजय भट्टः, मुख्यमंत्री जोरम थांगा एतस्य उद्घाटन सत्रे सम्मिलिताः अभवन्। त्रिदिनात्मकस्य पर्यटन माट इत्येतस्य आयोजनम् आइजोल नगरस्थे आर डेंग थुआमा क्रीडांगणे भवति। राज्यस्य वाणिज्योद्योग मन्त्रिणा डॉ आर ललथंग लियाना इत्यमुना गतदिने आइजोल नगरे असम राइफल्स प्रांगणे प्रदर्शन्याः उद्घाटनं कृतवान्। प्रदर्शन्यां हथकरघा, हस्तशिल्प, पर्यटन सम्बद्धानां वस्तूनां अनेके हट्टकाः स्थापिताः सन्ति। मिजोरम राज्यस्य पर्यटन मन्त्री रॉबर्ट रोमाविया रॉयटे उक्तवान् यत् दशम अन्ताराष्ट्रिय पर्यटनस्य माट इत्येतस्य आयोजनं पर्यटन मन्त्रालयेन अथ राज्यस्य पर्यटन विभागेन सम्मिल्य विहितम् अस्ति। एतस्य उद्देश्यं स्थानीय अन्ताराष्ट्रिय विपणिषु पूर्वोत्तर क्षेत्रस्य पर्यटन क्षमता विषये प्रबोधनम् अस्ति। मिस्र देशस्य शर्म अल शेख नगरे कॉप 27 शिखर सम्मेलनम् आयोजितम्। लघु द्वीप विकासशील राज्येष् परिवर्तनशील आधारभूत संरचनानां त्वरणम् इति विषये आयोजिते सत्रे केन्द्रीयः पर्यावरण मन्त्री भूपेन्द्र यादवः भागं गृहीतवान्। सः अवदत् यत् भारतं जलवायु परिवर्तन विषये आन्तरिक कार्याणि बहुपक्षीय सहकार्यं च कर्तुं प्रतिबद्धम् अस्ति। भारते मानवतायाः रक्षणार्थम् आह्वानस्य सर्वासां वैश्विक पर्यावरण चिन्तानां विरुद्धं निरन्तरं युद्धं करिष्यति। सः अवदत् यत् भारत सर्वकारः परिवर्तनशील जलवायु शासने SIDS इत्यस्य रक्षणार्थं दृढतया प्रतिबद्धः अस्ति। उत्तर भारतस्य केषुचित् भागेषु आगामिषु दिनेषु शीतस्थितेः संभावना अस्ति। भारतस्य ऋतु विज्ञान विभागेन उक्तं यत् पश्चिम हिमालय क्षेत्रे आगामि दिनेष् मृदुतः मध्यम पर्यन्तं वर्षा हिमपातः च भवितुं शक्नोति। शनिवासर पर्यन्तं दिल्ल्याः तापमानं क्रमेण न्यूनं भविष्यति इति अनुमीयते। विगत सप्ताहे हिमाचल प्रदेशस्य अनेकेष् क्षेत्रेष् महत् हिमपातः अभवत् येन तत्र शीतलहरी प्रकोपः तत्र वर्धितः संजातः इति वार्ताः।